अच्युतानंत गोविंद गोविंद विष्णु विष्णु नारायणामृत नारायणामृत रोगान्मे नाशय नाशय अशेषान् अशेषान् आशु आशु धन्वन्तरे धन्वन्तरे हरे हरे आरोग्यं आरोग्यं दीर्घं दीर्घं आयुष्यं आयुष्यं बलं बलं तेजः तेजः धियं धियं श्रियं स्वभक्तेभ्यः स्वभक्तेभ्यः अनुगृह्णन्तं अनुगृह्णन्तं वन्दे वन्दे धन्वन्तरिं धन्वन्तरिं हरिं हरिं धन्वन्तरेः धन्वन्तरेः इमं इमं श्लोकं श्लोकं भक्त्या नित्यं पठन्ति पठन्ति ये अनारोग्यं